वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्री गुरुभ्यो नमः। वंदे संस्कृतमातरम्। सर्वेभ्यः नमस्काराः। विश्वावसु संवत्सरस्य हार्दिक शुभाशयाः। प्रायः 60 संवत्सराणां नामानि तत्रापि आनुकूल्यम् अस्ति। श्लोकरूपेण श्लोकाः सन्ति। 60 संवत्सराणां नामानि बालानां सुलभतया बालैः अत्यन्त विनोदेन कण्ठपाठं कृत्वा एकैकवर्षस्य नाम अपि वक्तुं बालाः अपि पारयन्ति। अद्यतन आरम्भिकस्तोत्रे तृतीया विभक्तेः पदानि अधिकानि आसन्। केवलम् एवमेव यत् अहं चिन्तयामि उपयोगी अस्ति इति। कायेन तृतीया, वाचा वाक्शब्दः चकारान्त स्त्रीलिङ्गः वाचा, कायेन वाचा मनसा, इन्द्रियैः बहुवचने अस्ति, इन्द्रियैः बुद्ध्या आत्मना, तानि पदानि तृतीया विभक्तौ अस्ति। एवं विभक्तिपठनं भाषाम् अवगन्तुम् आवश्यकम्। पठनानन्तरं कुत्र कुत्र विभक्तयः उपयुक्ताः, कुत्र अस्ति इति किञ्चित् अन्वेषणम् एक्स्प्लोर् करणीयम्। तदा यद् अधीतं तद् हृद्गतं भवति, न विस्मरामः, सुलभमपि भवति। प्रायः एतान् श्लोकान् वयं प्रतिनित्यं वदामः। यद् वदामि तस्य अर्थः कः, किञ्चित् मनसि तस्य विषये कायेन वाचा मनसा अहं यत् करोमि, देहेन मनसि यत् चिन्तयामि, वाचा यद् वदामि, बुद्ध्या मनसि यत् मनः प्रेरयति खलु, मनस् इस् लैक् द कंट्रोलर and buddhi is the intellect that motivates the manas to do. बुद्ध्या आत्मना एवं यद्यद् अहं करोमि तद् नारायण इति समर्पयामि। अति सुलभोपायः। यद्यद् करोमि भवते अर्पयामि इति उक्त्वा। अस्तु, अत्र पद्मावत्याः विवाहसन्दर्भः वासवदत्त किञ्चित् पूर्वतन विषयम् उक्त्वा अनन्तरम् अग्रे गच्छामः। वासवदत्ता इदानीं तत्र प्रमदवने अस्ति, एकाकिनी, अत्यन्त खेदेन तत्र उपविष्टा अस्ति। तदा तत्र चेटी आगत्य किमर्थम् अत्र उपविष्टासि, कौतुकमालिका विवाहार्थं या मालिका आवश्यकी तद् भवत्या एव, भवती एव तस्य ग्रथनं करोतु इति वदति। amongst 64 kalas, माल्यग्रथनं, मालिका, the making garlands and the bouquets, even that is one form of art. अतः यद्यपि एषा राजकुमार्याः प्रायः सकल 64 कलासु इति वक्तुं न शक्नुमः, तथापि अत्यन्त प्रमुखकलासु ते परिणताः आसन्। अतः एषा अत्र आगच्छति, चेटी मालां भवती एव माला गुम्फनं करोतु इति। एतस्याः मनसि बहु पुनः दुःखं भवति, एतदपि मया एव करणीयं वा, प्रथमं मम आर्यपुत्रस्य अन्यस्या सह विवाहः सम्पत्स्यमानः अस्ति, तदेव पद्मावत्या सह, तदेव अतीव दुःखकरम्। इदानीं विवाहार्थं या माला अत्यावश्यकी, तदपि मया एव, तस्य रचनापि मया एव करणीया खलु। करुणाः खलु ईश्वरः। विधेः
किञ्चिदपि कारुण्यमेव नास्ति मम विषये इति सा बहु मनसि एव विलपति। तथापि तस्याः मनसि उदयनस्य विषये जनाः किं चिन्तयन्ति इति कुतूहलः अस्ति। अतः किं दर्शनीयः सः जामाता कथमस्ति, किं दर्शनीयः, किं सुन्दरः इति पृच्छति। एषा वदति चेति शक्यं भणितुं शरचापहीनः कामदेवः इति। शरचापहीनः, शर इत्युक्ते बाण, चापः धनुः अथवा कार्मुकः। शरचापहीनः कामदेवः, साक्षात् कामदेवः इव अस्ति, किन्तु केवलं कामदेवस्य हस्ते यदस्ति शरः, पुष्पबाणः, चापः तद् नास्ति इति. There is one beauty in using such words. You might have heard this verse. अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अफाललोचन शम्भुः भगवान् बादरायणः इति व्यासस्य विषये. अचतुर्वदनो, अचतुर्वदनः, he is Brahma but not four-headed. Dvibahuhu aparaha harihi, is none other than Vishnu but without four hands. But Dvibahuhu, two hands. Aphalalochanaha Shambhuhu, he is none other than Shankara but without the third eye. Bhagavan Badarayanaha. Badarayana is an adjective for Vyasa. So it is telling that Vyasa is none other than Trimurti Swarupa, but without these their special attributes. That is, in one way, enhancing the meaning. Atrapi चेटी यद्वदति शरचापहीनः कामदेवः इत्युक्ते एषः साक्षात् मन्मथः एव. कोऽपि पृच्छति किं पुष्पबाणः हस्ते अस्ति वा, तस्य हस्ते पुष्पबाणाः सन्ति वा इति, नास्ति. तथापि एषः द्रष्टुं मन्मथ इव सुन्दरः. तदा वासवदत्ता वदति भवत्वेतावत्, भवतु एतावत्. इदानीं सा एव प्रथमं पृष्टवती कथमस्ति, किं दर्शनीयः इति. इदानीं यदा सा तस्य वर्णनं करोति, भवतु एतावत् इत्युक्ते पर्याप्तम् इति वदति. सा पुनः अग्रे श्रोतुं न इच्छति. किं निमित्तं वारयसि? चेट्याः कुतूहलः. एषा एव प्रथमं पृष्टवती माम्, इदानीं किं निमित्तं वारयसि, किमर्थं पर्याप्तम्, एवम् अग्रे किमपि कथनं मास्तु इति, किं कारणम् इति पृच्छति. तदा वासवदत्ता वदति अयुक्तं परपुरुषसङ्कीर्तनं श्रोतुम्. एषा तु विवाहिता स्त्री अस्ति, पतिव्रताभिः अन्यपुरुषाणां विषये सङ्कीर्तनम् इत्युक्ते तेषां विषये अधिकं तेषां गुणकथनं वा तत् सर्वं श्रोतुम् अयुक्तम्, एतत् उचितं न इति वदति. चेटी अवगच्छति, ओ प्रायः तदेव स्यात् इति चिन्तयित्वा तेन हि गुम्फत्वार्या शीघ्रं. गुम्फतु सन्धिः अस्ति. गुम्फतु, गुम्फतु इत्युक्ते ग्रथनं करोतु. String the garland. Arya Pujya, it's a mark of respect. Shigram Gumphato. Then she says, she requests Vasavadatta to make the garland, string the garland quick, as soon as possible. Vasavadatta, iyam gumphami anayatavat. Astu, aham tu siddha asmi, gumphami तावत् आनय. यानि उपकरणानि आवश्यकानि, सूत्रं, पुष्पाणि, मालिकाः, तत्सर्वम् आनयतु इति वदति. एतत् सर्वं तत्र साक्षात् रङ्गमञ्चे एषा वदति, सा आनयति. तथा गृह्णातु आर्या. अत्रापि सन्धिः अस्ति. गृह्णातु आर्या, स्वीकरोतु इति. तत्र किम् अस्ति? पुष्पाणि सन्ति, एवमेव मालिकाः अपि सन्ति. Even this making garland, it comes in Pushpayurveda, that each signs you'll be
the different sciences that are in Samskrita. It is amazing. You name it, that is there here. If it is perfumery, excellent works are there. If it is about cooking, then Atyadbhuta Grantaha Santi. Whether it is for day-to-day living, or if it is for a higher intellectual level, or if it is scientific, for everything, Samskrita Bhashayam तद् अधिकृत्य ग्रन्थाः सन्ति. अत्र पुष्पायुर्वेद ग्रन्थे it's like a floral therapy nowadays, aromatherapy. Earlier maybe everything was forgotten for some time. Somebody has again started somewhere. He has read the translated version, or somewhere again it's slowly all these are becoming popular. For so many ailments, this aromatherapy is becoming very famous. So अतः पुष्पमाला मालया सह अनेकमूलिकाः, rosemary, this basil, citronella, I think we used to call it as paneer ele. Usually in garlands they used to tie that. One is it will break the monotony. Some colors, red, white, and then green. That is also there to beautify the garland. And the other reason was to they had some medicinal properties. So even when it is put on the person, bridegroom, usually, or even when one is honored, it used to have a pleasant feeling. They used to uh, wear it for a long time, so that was. And likewise, there are so many poisonous herbs also. Flowers also, there are so many poisonous flowers where in the bud, the stalk and the flower part, the tip of the flower, they have, it may be one drop, but still it is such strong poisonous, what we call that, makaranda, nectar. So maybe for us, for human beings, for insects, that is okay. So if everything is one different field. People who want to explore in all these fields, definitely there is ample scope. And no need to feel संस्कृते एतत् सर्वम् अस्ति वा, संस्कृते सर्वम् इत्युक्ते प्रपञ्चे यदस्ति सर्वं संस्कृते अस्ति. There is one more subhashita. अमन्त्रम् अक्षरं नास्ति, नास्ति मूलम् अनौषधम्, अयोग्यः पुरुषो नास्ति, योजकस्तत्र दुर्लभः. There is no syllable that is not fit to be a mantra. That means we do not know the worth of it. Nasti moolam anaushadham. Moolam is root. Nasti anaushadham, which is not fit to be a medicine. There is no herb, no root, which is not fit to be a medicine. Ayogyaha purushaha nasti. Likewise, nobody is born as useless. Then what is the reason? Why do we call somebody as useless, hopeless fellow, useless fellow? Tatha, or we take out some plants as weeds when we have plants that we want. If some other plants have grown, we remove it. And some letters we say, oh, what is the meaning? Hrim, Hram, Hrum, we do not know. But Yojakaha Tatra Durlabha, that is the punchline. Yojakaha is one who can put them to use, one who can make one syllable into a mantra, one root into a medicine, or one person, he may be good in something. We may not know that. So we cannot call a person who knows the so-called Ayogya strength, then that is Durlabha. People with such uh, quality who can make out the best of anything, that is rare to be found, it says. So it is because of this Mulika, I told that Subhashita. अस्तु, सा पृच्छति, सा तु पुष्पग्रथने निपुणा अस्ति, तथापि मे बी
The reason why Vasavadatta is asking is, in some she is from Ujjaini and now she has come to Magadha. It might be the reason that here some other plants are grown which she is not familiar. Ataha sa prichati varjayitva vilokya. She separates some herbs and then varjayitva she separates and looking at it sa prichati. इदं तावदौषधं किं नाम? इदं तावत् औषधम् एतस्य नाम किम् इति पृच्छति. औषधम् इत्युक्ते मूलिका. सा वदति अविधवाकरणं नाम. अविधवाकरणं मीन्स् दट् वर्ड्स् आफ् विडोहुड्. विधवा इत्युक्ते विडो, अविधवाकरणम्. एतस्य मूलिकायाः प्रयोजनं किम् इत्युक्ते एतस्य योजनेन इदानीं मङ्गलकार्यं खलु, विवाहमुहूर्तः. अतः यदि एतद् अधिकं तत्र उपयुज्यते चेत् तस्याः पत्युः आरोग्यस्य आरोग्यवर्धनं भवति इति. इत्युक्ते एतस्याः सुमङ्गलित्वम् इति वदन्ति खलु, तद् दीर्घं भवति. दीर्घसुमङ्गली भव इति तदर्थम् एतदिति वदति. तदा वासवदत्ता मनसि इदं बहुशो गुम्फितव्यं मह्यं च पद्मावत्यै च. सा चिन्तयति, ओ एतत् अत्यन्त आवयोः मम पद्मावत्याः च अतीव आवश्यकम्. अतः एतद् बहुशः इत्युक्ते किम् अधिकम् एतदत्र करोमि, उपयोगं करोमि, ग्रथयामि इति सा वदति. पुनः सा पृच्छति अन्यदेकं दर्शयित्वा, इदं तावदौषधं किं नाम? अन्यदपि एका मूलिका आसीत्. तदा तद् दृष्ट्वा सा पृच्छति, इदं तावत्, that's a very normal way of asking. Yes, by the way, like that. इदं तावत् औषधम्, अत्रापि सन्धिः अस्ति. इदं तावत् औषधं किं नाम? एतत् किम्? एषा मूलिका का? सा वदति चेति सपत्नीमर्दनं नाम. सपत्नीमर्दनम् इत्युक्ते सपत्नी, the literal translation is co-wife, but I don't think there is any such word that exists in the proper English. अत्र तु सौतन्, सवती एवं सादृश्यम् अस्ति. सपत्नीमर्दनम् इत्युक्ते क्रश युवर् को सिस्टर् आर् तस्याः दमनम् इति. तथा चेटी वदति. तत् श्रुत्वा एषा इदं न गुम्फितव्यम्, एतदत्र मालायां तत्र विवाहमालायाम् एतत् न योजनीयम्. I should not include this. न गुम्फितव्यम्. I should not use it while stringing. चेटी पृच्छति कस्मात्? तस्याः आश्चर्यं भवति. विधवाकरणं करोमि, सा तु मनसि उक्तवती. एतत् प्रायः किञ्चित् उच्चैः वदति. सा श्रुत्वा कस्मात्, किं कारणेन एवं न करोति इति पृच्छति. तदा वासवदत्ता तु अतीव चतुरा. तस्याः समयप्रज्ञा. यद्यपि किमपि मनसि दुःखेन किमपि वदति उदयनस्य विषये वा अथवा स्वस्य एतादृश्याः परिस्थितेः विषये वा, अनुक्षणं कथमपि स्वस्याः कथनं किञ्चित् यथा ते अन्यथा न चिन्तयेयुः. Somehow she tries to bring the situation under control so that nobody will suspect her. So अत्र चेटी पृच्छति किं कारणं, किमर्थं तत् सपत्नीमर्दनं न गुम्फति मालायां? तदा वदति वासवदत्ता, उपरता तस्य भार्या तन् निष्प्रयोजनम् इति. उपरता इस् डेड्. उदयनस्य भार्या तु मृता. इदानीं सवती कुत्र अस्ति? अतः तत् निष्प्रयोजनम्. अत्र
तत् निष्प्रयोजनम् इति। इदानीं किं तस्य उपयोगः कः? पत्नी एव नास्ति तस्य, सवती कुतः आगच्छति? तत्र तु किं तस्याः अपि अविधवा, विधवत्वं न इच्छति स्म, पद्मावत्याः अपि। यतः उभयोः पतिः उदयनः एव आसीत्, अतः तत्र अधिकं योजयामि इति उक्तवती। एतत्तु यदि पद्मावती इदानीं तस्याः सपत्नी। अग्रे यदा उदयनस्य अनन्तरं वासवदत्तायाः मेलनं भवति, तदा पद्मावत्याः कारणेन एतयोः दम्पत्योः मध्ये विरसः न भवेत् इति बहु चतुरा अस्ति सा। अतः इदानीम् एतत् न इति दूरं क्षिपति, एतत् निष्प्रयोजनम् इति। एतावदेव केवलं see how cleverly Bhasa brings in small, these are all very small things which bring out Vasavadatta's feeling, Padmavati's this thing, some situation that is that falls perfectly well into this marriage scene. Here itself something is happening and no word or no situation is meaningless here. That is the beauty of this drama, Swapna Vasavadatta. Not even one line or one word is put without any proper thinking. And he doesn't continue that further. He knows where to stop, how much to include. प्रविश्य अपरा, अपरा इत्युक्ते प्रायः एषा अन्या, किमर्थम् एषा चेटी न आगतवती विवाहमालिका, तद् कौतुकमालिकां स्वीकृत्य इति ताम् अन्विष्य आगच्छन्ती अस्ति। चेटी त्वरताम् आर्या, सा वासवदत्तां त्वरया मालां ददातु इति एवं वदति, प्रार्थनां करोति। त्वरतां, हेजन्, हरि अप् इति वदति। एष जामाता अविधवाभिः अभ्यन्तरचतुश्शालं प्रवेश्यते। पूर्वं तदा उक्तवती सः स्नानार्थं गतवान् अस्ति, शीघ्रमेव आगच्छति, अनन्तरं मुहूर्तमाला, परस्परमालायाः विनिमयः तत् सर्वं भवति इति उक्तवती खलु। इदानीं जामाता अविधवाभिः इत्युक्ते सुमङ्गलीभिः अभ्यन्तरचतुश्शालं, चतुश्शालं तद्दिनेव उक्तवती, यत्र एषः कार्यक्रमः जायमानः अस्ति तस्मिन् स्थले सः इदानीमेव आगच्छन् अस्ति अथवा आगतवान् अस्ति। प्रायः अन्यविधयः भवन्ति, शीघ्रमेव माला विनिमयः भवति, अतः त्वरतु आर्या। तदा वासवदत्ता तदा तत् कार्यं सम्पूर्णम् आसीत्। अयि वदामि, गृहाण एतत्, अत्रापि सन्धिः अस्ति, गृहाण एतत्। अयि इत्युक्ते सम्बोधनं, वदामि गृहाण एतत्। अत्र वदामि इत्युक्ते साक्षात् सा किमपि न वदति, किन्तु अस्तु स्वीकरोतु इति, तावदेव। शोभनम्, आर्ये गच्छामि तावदहं। चेटी पश्यति तस्याः, द एटिकेसी of that चेटी, she doesn't take it without appreciating the beauty of that garland. शोभनम्, आर्ये गच्छामि तावदहं, very beautiful garland indeed. आर्ये गच्छामि तावदहम्। अत्र सा वासवदत्तां न आह्वयति वा, तत् किमपि न वयं जानीमः, भासः अपि न किमपि तद्विषये न वदति। आगच्छति, एकैकस्याः अपि तेषां विषये एव चिन्ता। तत्र सुभाषितं मध्ये मध्ये सुभाषितं वदामि, यत् मम पाठनस्य क्रमः एव एषः, अतः किञ्चित् प्लीस् बेर् वित् मी। तत्र कन्या वरयते रूपं, माता वित्तं, पिता श्रुतं, बान्धवाः कुलमिच्छन्ति, मिष्टान्नमितरे जनाः। एकः विवाहसन्दर्भः, कः किम् इच्छति इति। कन्या वरयते रूपं, कन्यायाः किं प्रथमं तस्याः नरस्याभरणं रूपम् इति अन्यत् सुभाषितमस्ति। सा किम् इच्छति, यः मम पतिः भवेत्
सः अत्यन्त दर्शनीयः सुन्दरः भवेत्, हैण्ड्सम् भवेत् इति कन्या वरयते रूपम्। अन्यत् सा न चिन्तयति। स्वस्याः सख्यः भवन्ति, तेषां पुरतः मम पतिः एव सुन्दरतमः इति सा प्रशंसां कर्तुम् इच्छति। कन्या वरयते रूपं। माता वित्तं, मातुः चिन्ता, मम पुत्री कीदृशं गृहं गच्छति, अत्र तु राजकुमारी आसीत्, तत्र सर्वविधसौलभ्यम् अस्ति वा, बहु कार्यं करणीयं वा, जामातुः समीपे धनं कियदस्ति इति। अतः माता वित्तं। पिता श्रुतं। पिता, माता इस् एमोशनल्, पिता इस् वेरी लाजिकल् आर् प्राक्टिकल्। सः किं चिन्तयति, एषः कथं श्रुतम् इत्युक्ते शास्त्र वेल् रेड्। पूर्वं श्रुति इत्युक्ते इट् इस् द ओरल् ट्रेडिशन् आफ् लिसनिङ्ग् अण्ड् लर्निङ्ग्। श्रुतम् इत्युक्ते एतस्य अध्ययनविषये क्वालिफिकेशन्। इदानीन्तनकाले एषः किम् अधीतवान् अस्ति, यदि सम्यक् अधीतवान्, यत्र कुत्रापि एतस्य कार्यकरण सामर्थ्यं भवति, जीविकार्थं क्लेशः नास्ति इति तस्य चिन्ता। कन्या वरयते रूपं, माता वित्तं, पिता श्रुतं, बान्धवाः कुलमिच्छन्ति। बान्धवाः किम्, ओहो एते एतादृश उत्तमकुलीनाः, बहु प्रख्याताः, तेषां किम् उपयोगः अस्ति वा न जाने, किन्तु ते ओहो तस्मात् कुलात् एषः वरः आगतः अस्ति, पुत्री अपि एवं, तस्य प्रपौत्री एषा, वरः तस्य पौत्रः एतस्य, तेषां तावदेव। तथा बान्धवाः कुलम् इच्छन्ति, एवं भिन्नभिन्नरीत्या चिन्तयन्ति। किन्तु इतरे जनाः ये विवाहं द्रष्टुम् आगच्छन्ति, तेषां किम्, एषा सुवर्णं कियत् किलो अथवा ग्राम् सुवर्णं धरति इति वा किमपि चिन्ता नास्ति। मिष्टान्नं, भोजनं सम्यक् अस्ति वा, पर्याप्तं। मिष्टान्न इत्युक्ते विविधभक्ष्याणि, मिष्टान्नम् इतरे जनाः इति। अत्र किमर्थम् उक्तवती इत्युक्ते, चेटी अत्र आगतवती, सा तु आगत्य मालां स्वीकृत्य गतवती। तस्याः वासवदत्ता अत्र अस्ति, किमर्थं न आगच्छति इति अत्र भासः तु किमपि न वदति। अस्माकं मनसि किम् एषः भासः एवं मध्ये वासवदत्ता विषये किमपि कोऽपि न पृच्छति इति we will think why Vasavadatta has not been attending the marriage and all that. Each one is busy. Some of her friends are busy in merrymaking. These charities have lot of responsibilities. And दर्शक तस्य अग्रजः तस्य कन्यादानस्य चिन्ता, एवं एकैकस्य एकैकदायित्वं, responsibility has been given. चेट्याः कार्यं समाप्तं, तस्याः कार्यं किम् आसीत्, मालां स्वीकृत्य गन्तव्यम् आसीत्, अतः सा गच्छति। एवम् उभे निष्क्रान्ते, प्रथमम् एका चेटी आगतवती, अपरम् अन्या आगतवती। उभे निष्क्रान्ते, द्वे अपि ततः निर्गच्छतः। इदानीं पुनः वासवदत्तायाः मनसि गतैषा, अहो अत्याहितं, यत्किमपि भवतु, तस्याः मनसि दुःखं तु अत्यन्त असहनीयम् अस्ति। यतः पूर्वं विवाह यदा पद्मावत्याः पतिः उदयनः भविष्यति इति ज्ञातं, तदारभ्य तस्याः मनसि दुःखम् आरब्धम्। किन्तु इदानीं तु विवाहः सम्पन्नः एव, अतः अहो गता एषा, जस्ट वन स्मॉल रिमार्क हियर, गता एषा, चेटी गता, that means that remark tells, oh the marriage is over now. अहो अत्याहितं, पुनः पुनः एतद् अहो अत्याहितं, too much outrageous. आर्यपुत्रोऽपि नाम परकीयः संवृत्तः, इदानीं तु एतावत् पर्यन्तं तेनः आगतवान् अस्ति, विवाहः भविष्यति, एवं सर्वम् आसीत्। इदानीं सर्वं सम्पन्नम्, आर्यपुत्रः अपि नाम परकीयः संवृत्तः,
मम केवलं मम इति आसीत् सः। इदानीं परकीयः अहमेव अन्या आगतवती अस्ति। he has become a stranger to me. Stranger in the sense परकीयः, अन्यस्याः परः जातः। अविदा, अविदा इस् वन sort of exclamation. अहो अथवा अलास् तथा। शय्यायां मम दुःखं विनोदयामि यदि निद्रां लभे। सा किं कर्तुम् इच्छति? तत्रैव प्रकोष्ठं गत्वा तत्रैव प्रमदवने बहु तादृशस्थलं भवति, शयनं कर्तुमपि सौलभ्यमस्ति। सा चिन्तयति शय्यायां मम दुःखं विनोदयामि। प्रायः निद्रया निद्रया एव मम दुःखशमनं भवति यदि निद्रां लभे। अगेन वन कंडीशन, मम निद्रापि कुत्र, निद्रापि न निद्रापि मां बाधते, निद्राहीनता एव मां बाधते। यदि निद्रां लभे शय्यायां मम दुःखं विनोदयामि इति उक्त्वा सा अपि तद् रङ्गमञ्चात् निष्क्रान्ता। अत्र तृतीयाङ्कः समाप्यते। अद्य किं कुर्मः इत्युक्ते प्रथमम् अत्र किमपि संशयः तथा किमपि अस्ति चेत् पृच्छतु। अनन्तरं प्रथमाङ्कस्य श्लोकविषये किञ्चित् पश्यामः। अनन्तरं संशयः नास्ति चेत् साक्षात् अहं तत्र प्रथमाङ्कस्य श्लोकविषये पद्यानि यानि सन्ति तद्विषये किञ्चित् पुनरेकवारं तत् पश्यामः। यतः इदानीं मध्ये चतुर्थाङ्कम् आरम्भं कर्तुम् अहं न इच्छामि अत्रैव। And one more request, almost 3 ankas have been completed. You can write a gist of each anka. आङ्ग्लभाषया लिखन्तु। येषां सामर्थ्यमस्ति, सामर्थ्यविषये इति न, सर्वेषां सामर्थ्यम् अस्त्येव। इदमिदानीम् उक्तवती अयोग्यः पुरुषः नास्ति इति। सर्वे योग्याः, कोविदाः, सर्वे बहवः अत्र चतस्रः परीक्षाः संस्कृतभारत्याः कोविदपर्यन्तं लिखितवन्तः। अतः कोविदाः एव, कोविदा इट्सेल्फ इस् पण्डित। प्रयत्नं कुर्वन्तु सरलसंस्कृतभाषया लेखितुम् एकैकस्य अङ्कस्य। केवलं तन्न पात्रपरिचयः, you can make your own portrait of each character. How is Vasavadatta according to you? तत्र स्वातन्त्र्यम् अस्ति। वासवदत्ता भासस्य वासवदत्ता, मम विषये अहं किं चिन्तयामि, वासवदत्तायाः गुणाः के, उदयनस्य अथवा पद्मावत्याः, एवं भिन्न भिन्न पात्रचित्रणं। यतः अग्रे अग्रे यदा गच्छामः एतत् सर्वं पुनः कर्तुं समयः न भवति। अतः after, and we have time, you have sufficient time after Wednesday, you can start doing that. यदि कृतं महान् सन्तोषः, यदि न कृतं महाकुलप्रसूता is a विशेषणा वासवदत्ता. She is a noble born lady. तद् प्रथमाङ्के एव सखी तापसी अपि वदति आकारं दृष्ट्वा एव तथा भासते इति। अतः that means she is from a noble family. अस्तु, तत्र गच्छामः वा तर्हि? अस्तु, इदानीं किं करोमि, पृच्छामि। यः सिद्धः अस्ति हस्तम् उपरि करोतु, अनन्तरं तं पृच्छामि। First one, I am not able to read the name. I'll allow you to talk. Please introduce yourself because there are some letters. Astu? I am Koham. किं श्रूयते वा? किञ्चित् उच्चैः वदतु महोदय। श्रूयते वा? श्रूयते। मम नाम बालसुन्दरम्। ओ, अत्र कोऽहम् इति ओहोहो ज्ञातम् इदानीम्। अहं किम् एतत् कोऽहम् इति बहु जिज्ञासायुतप्रश्नः, कः अहम् इति। अस्तु, ज्ञातं वा इदानीं कः भवान् इति?
उत्तरं प्राप्तं वा महोदय? उत्तरं न प्राप्तम्। चतुर्थ पद्ये अस्मि। अस्तु, चिन्ता नास्ति। अनन्तरं भवान् वदतु महोदय, एकवारं पद्यं पठतु, अनन्तरं यद् यद् जानाति तत् सर्वं वदतु। पूर्वं त्वयाम्यभिमतं गतमेव मासि श्लाघ्यं गमिष्यसि पुनर्विजयेन भर्तुः कालक्रमेण जगतः परिवर्तमाना चक्रारपङ्क्तिरिव गच्छति भाग्यपङ्क्ति। उत्तमं, भाग्यपङ्क्तिः। भाग्यपङ्क्तिः। उत्तमं, बहु मधुरम् आसीत् श्रोतुम्। थैंक यू। अर्थं वदति वा? प्रयत्नं कुर्मः वा? करोतु। पूर्वं पदच्छेदं करोतु प्रथमम्। ओके। पूर्वं त्वया अपि अभिमतं गतमेवं गतम् एव एवम् आसीत् श्लाघ्यं गमिष्यसि पुनः विजयेन भर्तुः। उत्तमम्। कालक्रमेण जगतः परिवर्तमाना चक्राः तद् एकपदमेव, चक्रारपङ्क्तिः इव। ओके, चक्रारपङ्क्तिः इव गच्छति भाग्यपङ्क्तिः। उत्तमम्। अस्तु, अन्यस्य अवकाशं ददामि वा अर्थं वक्तुं? कैन् यू प्लीज म्यूट इट महोदय? मैथिली किं वदामि? अर्थं वदतु इति एतस्य। योगेन्द्ररायणः वासवदत्तां प्रति वदति, पूर्वं त्वया अपि अभिमतं गतमेव आसीत् श्लाघ्यं गमिष्यसि पुनर्विजयेन भर्तुः। गतमेव आसीत् श्लाघ्यं गमिष्यसि एवं गतमासीत् भर्तुः पुनर्विजयेन। एवं गतमासीत् इत्युक्ते कः अर्थः? एवं तत्र सन्दर्भः कः? उत्सारणम्, उत्सरता इति सर्वान् दूरीकुर्वन्ति। पूर्वं त्वया अपि एवं गतम् इत्युक्ते you were leading and people used to send other people, commoners, away. Evam gatam asit. You have been the leading leader who have astu इदानीमपि तावत् भवति इति योगेन्द्ररायण वासवदत्तां वदति। भवत्याः भर्तुः यदि पुनः विजयं भवति तदापि एवं भवति। पूर्वं यथा आसीत् तथैव तदस्थितिः भवति। कालक्रमेण यथा जगतः सर्वे विषयाः परिवर्तनं भवति कालक्रमेण, एवं कस्यापि भाग्यमपि परिवर्तनं भवति। यथा चक्रारपङ्क्तिः परिवर्तनं भवति, एवं सर्वेभ्यः भाग्यस्य अपि परिवर्तनं भवति। उत्तमम्। इदानीं भवती अत्र अस्ति, राज्ञी महाराज्ञी भूत्वा इदानीम् अत्र आश्रमे अस्ति, किन्तु भवत्याः अपि पुनः उदयनस्य राज्यप्राप्तेः अनन्तरं भवती पुनः सुखी भवति। अस्तु, अत्युत्तमं भगिनी, धन्यवादः। पूर्णिमा वदति वा? पूर्णिमा भगिनी अस्ति वा? श्लोकं मन्दं पठतु प्रथमं। किञ्चित् ध्वनिः
ध्वनिः क्षीणः अस्ति किञ्चित् क्षीणः अस्ति। इदानीं श्रूयते इदानीं पठतु। श्रूयते? श्रूयते सम्यक् श्रूयते। उत्सरतो एतत् दृश्यते वा? उत्सरतोत्सरकार्याः। धीरस्य आश्रमसंश्रितस्य स्क्रीन् मध्ये धीरस्याश्रमसंश्रितस्य वसतस्तुष्टस्य वन्यैः फलैः मानहरस्य जनस्य वल्कलवतस्त्रासः समुत्पाद्यते। उत्सिक्तो विनयादपेत पुरुषो भाग्यैश्चलैर्विस्मितः कोऽयं भो निभृतं तपोवनमिदं ग्रामीकरोत्याज्ञया। केवलम् अत्र निभृतम् इति अस्ति खलु, तत्र this whenever this mark is there, it has to be soft, like poyambo. It is not nibhritam. Poyambo nibhritam, very very soft, like amrita. Amrita tata na vaktavyam sarveshamapi. कोऽयं निभृतं तपोवनमिदं ग्रामीकरोत्याज्ञया। पदच्छेदं करोतु। धीरस्य आश्रमसंश्रितस्य वसतः वसतः वन्यैः फलैः तुष्टस्य पदच्छेद केवलं प्रथमं तुष्टस्य वसतः तुष्टस्य वन्यैः फलैः। वसतः भिन्नं न, you split the words wherever sandhis are there. प्रथमं वसतः तुष्टस्य वन्यैः फलैः एकपदम् एतत् मानार्हस्य एकपदमेव तत्र मानार्हस्य एवं न, because it's a samasa, you should not split. Okay. जनस्य वल्कलवतः त्रासः करेक्ट त्रासः समुत्पाद्यते। उत्तमम्। उत्सिक्तो is nothing but उत्सिक्तः। उत्सिक्तः विनयात् अपेत पुरुषः। विनयात् न किञ्चित् पास् करोतु तत्र। विनयात् अपेत पुरुषः भाग्यैः चलैः विस्मितः। को अयं भोः। को is nothing but कः न का इति न, कः अयं भोः। Then this must be निभृतं तपोवनम् इदं ग्रामीकरोति आज्ञया। उत्तमम्। किञ्चित् वदतु अर्थम्। अन्ये बहु सन्ति, अतः किञ्चित् सन्दर्भं वदतु, अनन्तरं अन्यस्य अवकाशं ददामि। I'll tell off in English. चिन्ता नास्ति भगिनी। So because Vasavadatta and Yogandharayana experiences this pushing away them and also the other people. So they think, does this happen even in village where all these people who have left city are staying in forest, wearing this bark dress and living on fruits and other things, whatever is available in the forest. So these people who have no what should I say, maybe someone have initiated this kind of
behavior. Hmm. They are wondering how can this happen even in a village or something like that. आश्रम अस्तु I उत्तमम् mean, ashrama. Yeah. अस्तु अन्यस्यापि अवकाशं ददामि जानकी वा जानकी नमस्ते नमस्ते आ, कदाचित् नामानि एवं सन्ति अत्र प्रथमं तु अत्र सम्यक् न दृश्यते the names appear in very light fonts and very small, and if it is very a bit not normal I cannot अस्तु जानकी एव खलु अस्तु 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 महोदय जानकी एव खलु अस्तु वदतु अर्थं वदतु एतस्य श्लोकस्य पद्यस्य धीरस्य आश्रम संश्रितस्य वसतः तुष्टस्य वन्यैः फलैः. So this like this sentence talks about the because the guardmen of Padmavati were like Duri Karoti all the people who were living in the ashram. So this talks about the ashram people that they are very patient. Dhirasya ashrama samshritasya, they live in ashrama. Vasata tushtasya vanai phalai, they live on the fruits that they get from forests. Manarhasya janasya, they are very respectable. Manarhasya janasya उत्तमं valkalavataः वल्कलवतः that is षष्ठी vibhakti valkalavataha of people who are wearing this bark garments valkalavan iti bhavati खलु tasya षष्ठी vibhakti valkalavataha of these valkalavataha valkalavataha people who wear clothes of bark, and trasah samutpadyate, they are causing trouble to these. tapasvijanaha iti So these are all the adjectives of the tapasvi jana or the people who are living in the ashram. So Yogandarayana is saying that these guardmen are causing trouble to these people, even though they are so kind-hearted and so simple. Then utsikto vinayat apet purusho. This I did not get. उत्सिक्तः गर्वितः somebody विनयाद् अपेतपुरुषः उत्सिक्तः चलैः भाग्यैः विस्मितः. Can you explain? I can explain the next one, but ko ayam bho. अस्तु वदतु यत् भवती जानाति. को ayam bho nibhritam tapovanamidam grami karotyagnya. So Yogandarayana is saying that who is this who is causing so much trouble in ashram and making this peaceful place also like a village. Grami karoti agnaya, with his or her order they are also making this ashram like a village. Tapovanam idam grami karoti. ग्रामी करोति इत्युक्ते दूषणं करोति, प्रदूषयति. उत्तमम्. अस्तु अन्यः कोऽपि last name अस्तु I'm not able to see but I have allowed you to speak. नमस्ते माता, अहं जानकी राजाराम अस्मि. अस्तु अत्र न दृश्यते अतः वदतु भगिनी, एतस्यैव किञ्चित् स्पष्टीकरोतु. अनन्तरं यत् जानाति पद्यस्य विषये छन्दः वा भवतु यत्किमपि भवन्तः एतद्विषये जानन्ति सर्वं वदतु. अस्तु. धीरस्य आश्रमसंश्रितस्य वसतः तुष्टस्य वन्यैः फलैः मानार्हस्य जनस्य वल्कलवत
वल्कलवतः त्रासः समुत्पाद्यते उत्सिक्तो विनयादपेतपुरुषो भाग्यश्चलै विस्मितः कोऽयं भो निभृतं तपोवनमिदं ग्रामीकरोत्याज्ञया। योगन्धरायणः वदति यदा जनाः तत्र आगत्य ते उत्सरन्तु पद्मावती आगच्छति इति दूरं गच्छतु इति यदा ते वदन्ति तदा एषः योगन्धरायणः मन्दं वदतु भगिनि। वदति, सः वदति आश्रमस्य विषये वदति। तत्र आश्रम तपोवनं कीदृशं तपोवनम् इत्युक्ते यत् तत्र जनाः कीदृशाः जनाः तत्र वसन्ति इत्युक्ते। अस्तु, प्रथम-द्वितीयपादस्य भगिनी सा जानकी भगिनी उक्तवती, तृतीय-चतुर्थपादस्य तत् कारणं किमर्थम् इति तद् वदतु। उत्सिक्तः गर्वितः विनयात् अपेतः, सः गर्वितः विनयात् अपेतः पुरुषः। कः पुरुषः? चञ्चलयुक्त। विनयाद् अपेत इत्युक्ते तस्य विनयः, नम्रता अथवा अन्य जनेषु करुणा स्वभावः किञ्चिदपि नास्ति। विनयात् अपेत पुरुषः। प्रथमं तु गर्वितः, विनयः अपि नास्ति इत्युक्ते तस्य कार्यम् एवम् अस्ति यत् विनयहीनस्य पुरुषस्य इव। दूरी तस्य नम्रता स्वभावः तस्मात् जनात् दूरी अभवत्। तादृशः एकः जनः। कः जनः? एतद् भाग्यं, चञ्चलयुक्तं भाग्यं किं चिन्तयति निरन्तरम् इति चिन्तयित्वा तस्मात् सः बहु आश्चर्यचकितः भूत्वा आज्ञां ददाति। इदं निवृत्तं वनं, अत्र निवृत्तम् इत्युक्ते शान्तं, शान्तं तपोवनं ग्रामीकरोतु। तपोवनं सर्वे अत्र तूष्णीं बहु एतादृश गर्वितजनाः सर्वे तत्र न आगच्छन्ति, बहु शब्दम् अपि न भवति। इदानीं सः एतादृशम् आज्ञां किमर्थं दत्तवान्? तत्र ग्रामी भवति, बहु शब्दाः भवन्ति, एतादृश सः आज्ञां दत्तवान्। कः एतादृशीम् आज्ञां दत्तवान् इति योगन्धरायणः वदति। अत्युत्तमं भगिनि। शार्दूल विक्रीडितम् अस्ति। सूर्याश्वै रसजास्तथा सगुरवः शार्दूल विक्रीडितं तद् छन्दस् अस्ति। उत्तमम्, अत्युत्तमम्। नमस्ते महोदय। पूर्वतनं एतन्नस्ति। अस्तु, कः वदति? मुक्कै कृष्णमूर्ति महोदय। महोदय, I have allowed you to speak. अस्ति वा? भृत्यैर्मगधराजस्य स्निग्धैः कन्यानुगामिभिः दृष्टुमुत्सार्यते सर्वः तपोवनगतो वर्जनः। उत्तमं, पदच्छेदं करोतु। भृत्यैः मगधराजस्य that is विसर्गरेपा स्निग्धैः कन्यान् अनुगामिभिः दृष्टम् उत्सार्यते सर्वः तपोवनगतो जनः। So the अन्वयं could be स्निग्धैः मगधराजस्य कन्या अनुगामिभिः मृत्यैः
सर्वः तपोवनगतजनः दृष्टम् उत्सार्यते. अर्थं वदतु. अर्थं वदति वा महोदय? I'm unable to. अस्तु, पठितवान् खलु, उत्तमं. भारती. नमस्ते भगिनी. नमस्ते. श्रूयते वा? श्रूयते. वदामि वा? वदतु. वदतु. मगधराज्यस्य भृत्यैः मगधाधिपस्य सेवकैः स्निग्धैः स्नेहयुक्तैः कन्यानुगामिभिः स्नेहयुक्तैः भृत्यैः. स्निग्धैः is an adjective for भृत्यैः. न श्रूयते. Snigdaihi, that's an adjective for what type of sevakas they were. Very loyal. They were atyanta snehapurnaah rajanam prati. मगधाधिपस्य स्निग्धैः सेवकैः. करेक्ट भगिनी? करेक्ट. साधु. कन्यानुगामिभिः कन्यां राजकुमारी पद्मावतीं अनुसरन् ये अनुसरन्ति तैः भृत्यैः सेवकैः दृष्ट. किं क्रियते? बलात् सर्वस्तपोवनगतो जनः आश्रमवासिनः जनान् उत्सार्यते अपसार्यते दूरीकरोति इत्यर्थः. अनुष्टुप् वृत्तम्. उत्तम. धन्यवादः. अस्तु, समयः समाप्तः. किञ्चित् अग्रेपि मध्ये मध्ये यदा कदाचित् अङ्क संशयः नास्ति चेत् तथा एतत् कुर्मः. अस्तु वा? अद्य समापयामः. ये वक्तुम् इच्छन्ति पुनः अवकाशः दीयते, अतः निराशाः न भवेयुः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. धन्यवादाः. शुभरात्रिः. यदा अहं प्रश्नान् पृच्छामि अत्र, कृपया भीताः न भवन्तु. अहं निरायुधा अस्मि, मम हस्ते आयुधं नास्ति. अनन्तरम् अहं तु दूरे अस्मि. किमपि तत्र युष्माकं पुरतः यदि स्यां तदापि किमपि न करोमि अहं. किन्तु I'll be happy if many of you participate in this. And पुनः वदामि, संस्कृतेन एव वक्तव्यम् इति नियमः नास्ति. If you can, you please tell. Otherwise you can tell in English or Kannada. Or some languages here which are understood by everybody. अतः सर्वे एषः अवकाशः. भवान् अहं न सम्यक् न जानामि, I do not know. If you know 2 lines, no problem. If you can explain everything, fine. तत्र किमपि तत्र I am not grading or giving any rank. एषः संस्कृतेन उक्तवान् अत्युत्तमम्, एषः कन्नडभाषया उक्तवान्. न तथा किमपि नास्ति. एतस्य कार्यागारस्य उद्देशः कः? सर्वैः सर्वम् अवगन्तव्यम्. You should be able to understand every word, and it indirectly helps you to understand other shlokas also. Whatever you have been reciting, it can be some stotra,
when you are familiar with the words, the same word might have appeared in some shloka. So किमपि तत्र कामातुराणां न भयं न लज्जा इति अस्ति, किन्तु अहं चिन्तयामि विद्यातुराणां न भयं न लज्जा, भयमपि न भवेत्, यः पाठयति सः यदा पृच्छति भीताः न भवेयुः, अनन्तरं लज्जा अहं शुद्धं वदामि अथवा किमपि दोषं करोमि अन्ये किं चिन्तयेयुः तद्विषये एव खलु लज्जा किमर्थं भवति, अतः एतद्वयमपि मास्तु, लज्जा अपि मास्तु, भीतिः अपि मास्तु, निस्सङ्कोचं यद् भवन्तः जानन्ति तत् सर्वे तत्र पुनः पुनः ये एकवारम् उक्तवन्तः अहं तेषां नामानि स्मरामि, अतः यदि नूतनाः सन्ति तेभ्यः तत्र वक्तुम् अवसरं कल्पयामि, कृपया तथा अधिकाः अत्र वक्तुम् आगच्छन्तु अग्रे, अस्तु वा? परश्वः 6:30 पुनर्मिलामः। शुभरात्रिः। धन्यवाद भगिनी।